सर्वेषां हार्दं स्वागतं। कक्षायाः आरम्भं कुर्मः। आदौ प्रार्थनां कुर्मः। गुरुरेव गतिर्गुरुमेव भजे, गुरुनैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोः, मतिरस्ति गुरौ मम पाहि गुरो। सर्वेषां हार्दं स्वागतम्। अद्य वयं धातुमेकं पुनश्च ऋष्यशृङ्गपुरम् इति पाठस्य अभ्यासं पुनः पठनाभ्यासं च कुर्मः। तत्र पूर्वं वयं इन्दुः इति पाठे उदेति इति किञ्चित् क्रियापदं पठितवन्तः। तत्र उत्तिति उपसर्गः भवति, इणगतौ इति धातुः। तद्वयं पूर्वं ज्ञातवन्तः। तस्य रूपाणि कथं भवन्ति इति अद्य पठामः। रजनी भार्गव भगिनी। राम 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 भगिनी। राम राम राम। पाठयामि, अनुवदतु। अथ इणगतौ अदादिः परस्मैपदि सकर्मकः कर्तरी वर्तमान एति इथ यन्ति, एषि इथ इथ, एमि इवः इमः। धन्यवादः भगिनी। धन्यवादः। अग्रे अदिति भगिनी। राम राम राम। राम राम राम। पाठयामि, अनुवदतु। इणगतौ धातुः। इणगतौ धातुः। वर्तमानकाले। वर्तमानकाले। लट्लकार परस्मैपदरूपाणि। लट्लकार परस्मैपदरूपाणि। एति इतः यन्ति। एति इतः यन्ति। एषि इतः इथ। एषि इतः इथ। एमि इवः इमः। एमि इवः इमः। सम्यक् भगिनि, धन्यवादः। धन्यवादः। अग्रे बृन्दा भगिनी। राम राम राम। इणगतौ धातुः। इणगतौ धातुः। वर्तमानकाले। वर्तमानकाले। लट्लकार परस्मैपदरूपाणि। लट्लकार परस्मैपदरूपाणि। एति इतः यन्ति। एति इतः यन्ति। एषि इथः इथ। एषि इतः इथ। एमि इवः इमः। एमि इवः इमः। सम्यक् भगिनि। तत्र मध्यमपुरुषे बहुवचने इथ इति महाप्राणः। धन्यवादः। अग्रे अग्रे वयम् उदेति इत्यस्य रूपाणि कथं भवन्ति इति पठामः।
अत्र उत्तिति उपसर्गः इणुगतौ इत्येव धातुः। कृष्णप्रसाद महोदय वर्तमानकाले लट्लकार परस्मैपदरूपाणि लट्लकार परस्मै पदरूपाणि उदेति उदितः उद्यन्ति उदेति उदितः उद्यन्ति उदेशि उदितः उदिता उदेशि उदितः उदिता उदेमि उदिवः उदिमः उदेमि उदिवः उदिमः। धन्यवादः महोदय। धन्यवादः। अग्रे सत्यजित् महोदय। नमो नमः। नमो नमः। वर्तमान काले लट लकार परस्मै पद रूपाणि उदेति उदिताः उद्यन्ति उदेशि उदिताः उदिता उदेमि उदिवाः उदिमः। पुनः मध्यम पुरुषम् एकवारं वदतु महोदय। उदेशि उदिताः मूर्धन्य शकारः उदेशि उदेशी उदिताः उदिता उदेमी उदिवाः उदिमः। धन्यवादः महोदय। नमो नमः। अग्रे ददाति इति क्रियापदम् अस्य रूपाणि किञ्चित् भिन्नानि भवन्ति यथा सामान्य भवति भवतः भवन्ति इति यथा सामान्य रूपाणि भवन्ति तद्वत् न भवति। तत् कथं रूपाणि भवन्ति इति पश्यामः पठामः च। जयतु संस्कृतम् इति महोदयस्य नाम किम्? नमो नमः भगिनि, अहं निकुञ्जः अस्मि, निकुञ्ज रावल् कोलकातायाम्। अस्तु, पाठयामि महोदय, अनुवदतु। द्विवारं पठितव्यं किम्? अस्तु अस्तु। वर्तमानकाले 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 लट्लकार परस्मै पदरूपाणि लट्लकार परस्मै पदरूपाणि लट्लकार परस्मै पदरूपाणि ददाति दत्तः ददति। धन्यवादः महोदय। धन्यवादः भगिनि। अत्र प्रथमपुरुष बहुवचने पुनः प्रायः एकवचनरूपाणि वयं सामान्यतया ज्ञातुं शक्नुमः, परन्तु द्विवचने बहुवचने च अवधानम् यच्छन्तु यदा पठनं कुर्वन्ति तदानीम्। अग्रे घनश्याम महोदय। राम राम महोदय। राम राम राम। धन्यवादः महोदय। धन्यवादः। अग्रे रमा भगिनी। राम राम राम।
राम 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 भगिनी वर्तमान काले वर्तमान काले लट्लकार परस्मै पद रूपाणि लट्लकार परस्मै पद रूपाणि ददाति दत्तः ददति ददाति दत्तः ददति द्विवारं ददाति दत्तः ददति ददासि दत्तः दत्तः ददासि दत्तः दत्तः ददासि दत्तः दत्तः ददामि दद्वः दद्मः ददामि दद्वः दद्मः ददामि दद्वः दद्मः सम्यक् धन्यवादः धन्यवादः लीना भगिनी राम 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 भगिनी राम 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 पाठयामि अनुवदतु हां दुदाई दाने भूतकाले लंगलकार परस्मै पद रूपाणि लंगलकार परस्मै पद रूपाणि अददात अददत अदत्ताम अददुहु अददात अदत्ताम अददुहु अददात अदत्ताम अददुहु अददाह अदत्तम अदत्त अददाह अदत्तम अदत्त अददाह अदत्तम अदत्त अददाम अदद्व अदद्म अददाम अदद्व अदद्म अददाम अदद्व अदद्म सम्यक् भगिनी धन्यवादः धन्यवाद भगिनी राजेश्वरी भगिनी राम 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 भगिनी राम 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 दुदाई दाने भूतकाले भूतकाले लंगलकार परस्मै पद रूपाणि लंगलकार परस्मै पद रूपाणि अददात अदत्ताम अददुहु अददात अदत्ताम अददुहु पुनः अददात अदत्ताम अददुहु अददाह अदत् तम अदत्त अददाह अदत्तम अदत्त अददाह अदत्तम अदत्त अददाम अदद्व अदद्म अददाम अदद्द अदद्व अदद्म अददाम अदद्व अदद्म सम्यक् धन्यवादः धन्यवादः अग्रे गोपाल कृष्णन महोदय राम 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 दुदाई दाने आज्ञार्थे प्रार्थनार्थे आज्ञार्थे प्रार्थनार्थे लोट्लकार परस्मै पद रूपाणि लोट्लकार परस्मै पद रूपाणि ददातु दत्तात् दत्ताम् ददतु देहि दत्तात् दत्तम् दत्ता
दत्तम दत्त दत्तम दत्त ददानि ददाव ददाम ददानि ददाव ददाम ददानि ददाव ददाम धन्यवाद अग्रे ज्योतिलक्ष्मी भगिनी ज्योतिलक्ष्मी भगिनी अस्ति वा अस्तु अनन्तरम् अवकाशं कल्पयामि नटराज महोदय हरि ओम् नटराज महोदय ध्वनिः न श्रूयते हरि ओम् हा अधुना श्रूयते दुदाय दाने आज्ञार्थे प्रार्थनार्थे आज्ञार्थे प्रार्थनार्थे लोट्लकार परस्मैपदरूपाणि ददातु दत्तात् दत्ताम् ददतु ददातु दत्तात् दत्ताम् ददतु ददातु दत्तात् दत्ताम् ददतु देहि दत्तात् दत्तम् दत्त देहि दत्तात् दत्तम् दत्त देहि दत्तात् दत्तम् दत्त ददानि ददाव ददाम दधानि ददाव ददाम दधानि ददाव ददाम तत्र उत्तमपुरुषे दधानि इति महाप्राणः श्रूयते परन्तु ददानि इति अल्पप्राणः एव ददानि धन्यवादः वेङ्कटसुब्बय् महोदय नमो नमः महोदय नमो नमः दुदायि दाने दुदायि दाने दुदायि दाने भविष्यत्काले लुट्लकार परस्मैपदरूपाणि दास्यति दास्यतः दास्यन्ति दास्यसि दास्यथः दास्यथा दास्यामि दास्यावः दास्यामः सम्यक् महोदय धन्यवादः धन्यवादः संध्या भगिनी हरि ओम् भगिनी पाठयामि अनुवदतु दुदायि दाने भविष्यत्काले लृट्लकार परस्मैपदरूपाणि लृट्लकार परस्मैपदरूपाणि
दास्यति दास्यतः दास्यन्ति दास्यति दास्यतः दास्यन्ति दास्यसि दास्यतः दास्यथ दास्यति दास्यतः दास्यथ दास्यसि दास्यतः दास्यथ दास्यामि दास्यावः दास्यामः दास्यामि दास्यावः दास्यामः दास्यामि दास्यावः दास्यामः सम्यक् भगिनि धन्यवादः भगिनि एवं ददाति इत्यस्य लट् लिट् लोट् लङ् रूपाणि एवं भवन्ति अग्रे